ग्रामं ग्रामं गच्छामि संस्कृतशिक्षां यच्छामि सर्वेषामपि तृप्तिहितार्थं सुखेशं नहि गणयेन हिते प्रयत्ने किं न लभ्यते हिते प्रयत्ने किं न लभेत एवं सन्ति विचारा धीरभगीरथ वंशोऽस्माकं धीरभगीरथ वंशोऽस्माकं वयं वयं तु तु कृतनिर्धारा कृतनिर्धारा वयं तु वयं तु कृतनिर्धारा या माता संस्कृतमूला यस्य व्याप्तिः सुविशाला वाङ्मयरूपा सा भवतु लसतु चिरं सा वाङ्माला नाद्यां जगद्व्यापिनीं बीडापुस्तकधारिणी अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। नमो नमः गुरु। राधे राधे। नमो नमः। सर्वेषां स्वागतमस्ति। मित्राणि समुपस्थितानि सन्ति यथावन्तः एव भवन्ति वा अद्य कुत्रचित् केचन जनाः आगन्तुमपि शक्नोषि वा प्रतीक्षां आरम्भं कुर्मः तावत् आगच्छेयुः शनैः तेषां प्रवेशः। अहं बहिः गतवान् आसं तत्र कश्चित् सांसारिकदोषः मार्गे दोषः समुत्पन्नः तत्र मम यानस्य कुञ्चिका लुप्ता जाता तेन कारणेन एकं मित्रम् आहूय किञ्चित् वैकल्पिकव्यवस्थां कारितवान्। तत्पश्चात् कुञ्चिका न मिलति वा पुनश्च न मिलति इदानीं तत् अन्वेषणं जायमानं विद्यते। लभेत भगवत्कृपया। अस्तु पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। नेपाल अन्तर्जालिकविद्यालयद्वारा सञ्चालितायाम् अस्माकं संस्कृतसम्भाषणकक्षायां भवतां समेषां हार्दं स्वागतं व्याहरामि। अद्य प्रतिदिनमिव वयं सम्भाषणे कक्षायां समुपस्थिताः स्मः। अद्य कश्चित् लघुकारणेन कश्चित् विलम्बो जातः तदर्थम् अहं नितरां क्षन्तव्योऽस्मि। भवतां समयेन उपस्थितिः अस्ति मम आगमनं कश्चित् विलम्बो जातः। सप्तमी विभक्तेः तत्र अस्माकम् अध्ययनं यः जायमानम् आसीत् तत्र कथं तस्य सप्तमी विभक्तेः प्रयोगः भवति इति विषये अस्माकं परिचर्चा यः प्रचलन्ती आसीत् तत्रैव आधारीकृत्य अद्य वयम् अग्रे अध्ययनं कुर्मः। समीचीनम्। अग्रे यः वयं किं किं पठितवन्तः तत्र क्रियापदानां विभज्य प्रयोगं वयं कृतवन्तः तथा च संख्यापाठम् अस्माभिः प्रतिदिनं कर्तव्यं। समीचीनं। संख्यापाठे तत्र आलस्यं न करणीयम्। इदानीं 5 निमेषं स्वीकृत्य मिलित्वा एकवारं वयं संख्यापाठं कुर्मः। 5 निमेषं स्वीकुर्मः। तत्र 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24
पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्टिः एकषष्टिः द्विषष्टिः त्रिषष्टिः चतुष्षष्टिः पञ्चषष्टिः षट्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः सप्ततिः एकसप्ततिः द्विसप्ततिः त्रिसप्ततिः चतुस्सप्ततिः पञ्चसप्ततिः षट्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः द्व्यशीतिः त्र्यशीतिः चतुरशीतिः पञ्चाशीतिः षडशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतं शतं विहाय भोक्तव्यं कोटिं त्यक्त्वा हरिं भजेत् इति एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खपद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एतावत् वयम् अध्ययनं कृतवन्तः। तस्य पुनरावृत्तिं कृत्वा वयम् अग्रे गच्छामः। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते अधमाधनमिच्छन्ति धनं मानं च मध्यमा उत्तमा मानमिच्छन्ति मानो हि महतां धनम् इति कृत्वा वयं तत्र सप्तमी विभक्ति को अर्थ मा भन्ने हुन्छ। एतावत् वयं यः परिचर्चां कृतवन्तः। इतः अग्रे अहम् अद्य नेतुम् इच्छामि। तत्र अस्माकं शब्दानां प्रकाराः पूर्वं वयं पठितवन्तः। शब्दानाम् अकारान्त पुल्लिङ्गशब्दाः सन्ति यथा मञ्चः पर्यङ्कः विद्यालयः यिनीहरूको सप्तमीमा एतेषां शब्दानां मञ्चः मञ्चे हस्तः हस्ते हस्ते मुखाच्छादकम् अस्ति हस्ते किम् अस्ति हस्ते मुखाच्छादकम् अस्ति हस्तः हस्ते हात्मा त्यस्तै पर्यङ्के विद्यालये वित्तकोशे कटे एवं प्रकारेण मन्दिरं मन्दिरे वनं वने वने वृक्षाः सन्ति वने पशवः भवन्ति वने ऋषिः तपस्यां करोति न वा वने युवकाः गच्छन्ति न वा एवं प्रकारेण तत्र सप्तमी विभक्तेः प्रयोगं कर्तुं शक्यते। तथैव आकारान्त शब्दानाम् आकारान्त यथा रमा रमायां शाला शालायां माला मालायाम् एवं प्रकारेण प्रेङ्खा प्रेङ्खायां शिशुः प्रेङ्खायाम् अस्ति भगिनी पाकशालायां पचति पाकशालां मा पकाउँदछिन् माता स्थालिकायां भोजनं परिवेशयति आमा थालमा भात पस्किनुहुन्छ स्थालिका स्थालिकायां जना वाटिकायां भ्रमन्ति अध्यक्षः सभायां भाषणं करोति सभा सभायाम् एवं प्रकारेण मापिका मापिकायां शिला शिलायां शिला शिलायां बालकः तिष्ठति बालकः शिलायां तिष्ठति एवं प्रकारेण आकारान्त शब्दानामपि तथैव वयं प्रयोगं कर्तुं शक्नुमः। तत्पश्चात् वयम् अग्रे गतवन्तः। अद्य अग्रे नयामि। तत्र मञ्चे बालकाः सन्ति न वा वृक्षे वानराः सन्ति सभायां पण्डिताः सन्ति सभायां जनाः सन्ति एवं वयं यः पठितवन्तः। अग्रे गच्छामः।
हामीले अकारान्त र आकारान्त शब्दको सप्तमीमा के रूप हुन्छ भनेर बुझ्यौं हो। अब किञ्चित् अग्रे गच्छामः इदानीं। तत्र इकारान्त दीर्घ इकारान्त शब्द भवति अस्माकं नदी न वा। नौका नद्यां चलति, नदी नद्यां, नौका नद्यां चलति, नौका नदीमा चल्दछ। औषधं कूप्याम् अस्ति, कूपी कूप्यां, कूपी कूप्यां। औषधं कुत्र अस्ति? औषधं कूप्याम् अस्ति। वस्तूनि प्रदर्शिन्यां सन्ति, वस्तूनि कुत्र सन्ति? वस्तूनि प्रदर्शिनी प्रदर्शिन्यां, प्रदर्शिनीमा वस्तुहरू छन्। राजपालः राजधान्यां तिष्ठति, राजपालः कुत्र तिष्ठति? राजधान्यां तिष्ठति। समीचीनम्। एवं रीत्या नद्यां किं किं चलति, नद्यां के गच्छन्ति वदन्ति वा? नद्यां के तिष्ठन्ति? नदी शब्दस्य प्रयोगं कृत्वा नदी नद्यां, भगिनी भगिन्यां, लेखनी लेखन्यां, एवं प्रकारेण वदन्तु शब्दानां तत्र वाक्यानां प्रयोगं कुर्वन्ति वा? नद्यां किं किं भवति? नद्यां जलचरं तिष्ठति वसति। नद्यां मत्स्याः भवन्ति। नद्यां के भवन्ति? कच्छपः, मकरः, कर्कटः, बहवः जलप्रवाहः भवन्ति। किं भवति? नद्यां जलस्य प्रवाहः के गुरुदेव? नद्यां जलप्रवाहः भवति। नद्यां प्रवाहः अस्ति। नद्यां गङ्गटाः भवन्ति। कर्कटाः, कर्कटः, कर्कटराशि अपि अस्ति किल? कर्कटाः भवन्ति। नद्यां मीना भवन्ति। मीना भनेको माछो हो। मीना, मत्स्य अपि वक्तुं शक्यते, मीना अपि अस्ति। नद्यां मीनाः सन्ति। नद्यां सङ्घादयः अपि भवन्ति वा? नद्योपरि किं भवन्ति? नद्योपरि वहनी अस्ति। नद्यां वहनी अस्ति। कमलादीनि पुष्पाणि अपि भवन्ति वा नद्यां? वदन्तु वाक्यानि। नद्यां नीलोत्पलाः सन्ति, नीलोत्पलाः सन्ति। नद्यां नीलोत्पलानि सन्ति। उत्तमम्। फलानि सन्ति। अस्तु। कूप्यां किम् अस्ति? कूप्याम् औषधम् अस्ति, कूप्यां जलम् अस्ति। अन्यत् किं किं भवितुं शक्नोति? कूप्यां बोतलमा कूप्यां मदिरा अस्ति। कूप्यां मदिरा अस्ति। कूप्यां दुग्धम् अस्ति। कूप्यां दुग्धम् अस्ति। उत्तमम्। घृतम् अस्ति, कूप्यां घृतम् अस्ति। अस्तु। नद्याः सर्पाणि भवन्ति। कूप्यां अनेकानि मसलानि चूर्णम् अस्ति। उत्तमम्। औषधचूर्णम् अस्ति। कूप्याम् औषधचूर्णं भवति। पुष्पदहाल् जी किम् उक्तवान् पुनः? कूप्याम् अनेकानि चूर्णादि अस्ति। कूप्याम् अनेकानि चूर्णानि मसलानि चूर्णादि चूर्णानि सन्ति। चूर्णादि सन्ति। मसलानि भनेको थिएँ गुरु, मसलानि मिल्दैन होला। तो अलिक मिलेन है। अस्तु। वस्तुनि प्रदर्शिन्यां सन्ति। प्रदर्शिनीमा त धेरै कुरा हुन सक्छन्। प्रदर्शिन्यां किं किं सन्ति वदन्ति वा? प्रदर्शिन्यां जनाः सन्ति, क्रीडनकानि भवन्ति, वदन्ति वा? प्रदर्शिन्यां फल सन्ति। प्रदर्शिन्यां फलानि सन्ति, वस्त्राणि सन्ति। पूर्णं वाक्यं वदन्तु।
प्रदर्शिन्यां कूपी सन्ति कूप्या सन्ति प्रदर्शिन्यां खाद्यपदार्थानि सन्ति प्रदर्शिन्यां खाद्यपदार्थाः सन्ति उत्तमम् प्रदर्शनी क्रीडा सामग्री प्रदर्शनीं क्रीडा सामग्री प्रदर्शन्यां के हुन्छ अरू यानानि अपि तत्र भवन्ति वा पुस्तकानि यानानि खाद्यवस्तूनि क्रीडनकानि न वा वस्त्राणि उपानहानि उपनेत्राणि कन्दुकानि किमपि किमपि घटिकानि घटिकाः तत्र अस्तु राज्यपालः राजधान्यां तिष्ठति अस्माकं देशस्य राजधान्यां किम् अस्ति वर्णनं कुर्वन्तु राजधान्यां प्रदूषणः अस्ति राजधान्यां प्रदूषणम् अस्ति राजधान्यां किम् अस्ति वदन्ति वा विविध पुस्तकानि राजधान्यां पालिन्सा राजधान्यां स्वयंभू अस्ति राजधान्यां स्वयंभू विविध अस्ति पुस्तकानि प्रदर्शन्यां राजधान्यां पशुपतिक्षेत्र अस्ति राजधान्यां सर्वकार्यकार्यालयः अस्ति समीचीनं राजधान्यां बागमती नदी प्रवहति समीचीनं राजधान्यां बागमती नदी प्रवहति समीचीनं राजधान्यां विभिन्न सुन्दरं रमणीय क्षेत्रादि वर्तते राजधान्यां सुन्दराणि क्षेत्राणि वर्तन्ते उत्तमं समीचीनम् अस्तु अग्रे गच्छामः देवः मन्दिरे अत्र मन्दिरं नपुंसकलिङ्गस्य कृते अत्र पृथक् दत्तं मन्दिरं मन्दिरे जलं जले वनं वने पशवः वने भवन्ति तत्र पुल्लिङ्ग इव तत्र नपुंसकलिङ्गस्य अपि सप्तमी विभक्तौ एव रूपं भवति न वा मन्दिरे देवः मन्दिरे अस्ति वा देवः कुत्र अस्ति मन्दिरे अस्ति मन्दिरे शिला घण्टा अस्ति घण्टा अस्ति घण्टा अस्ति दीपकः अस्ति दीपकः अस्ति पुजारी अस्ति अस्तु पुजारी अस्ति पूर्णं वाक्यं वदन्तु तत्र एकमेव कथनं न मन्दिरे इति प्रयोगं कृत्वा पुजारी मन्दिरे अस्ति अर्चकः मन्दिरे अस्ति मन्दिरे विविधानि शास्त्राणि सन्ति मन्दिरे विविधानि शास्त्राणि सन्ति साधुवाक्यं वदन्तु शस्त्राणि सन्ति अपि मन्दिरे शस्त्राणि अपि भवन्ति वा भगवतः शस्त्राणि देवीनां तत्र शस्त्राणि अपि भवन्ति शास्त्रशस्त्राणि च भवति शस्त्राणि च मन्दिरे भवति अस्तु उत्तमं समीचीनम् एवं प्रकारेण जले उक्तवन्तः नद्यां यद् भवन्ति जले अपि तदेव भवन्ति वने प्राणिनः वने विहरन्ति पर्यटकाः वने विहरन्ति व्याधाः वने विहरन्ति वने अथवा के चलन्ति के भ्रमन्ति के गच्छन्ति सर्वमपि वक्तुं शक्यते शिकारी गच्छन्ति खरचरयः अपि अस्ति ते सर्वेषां व्याघ्रः वने चलन्ति अस्तु जले मत्स्याः विचरन्ति जले मत्स्याः विचरन्ति वने के तिष्ठन्ति वदन्ति वा वने मयूराः तिष्ठन्ति
व्याघ्रं तिष्ठन्ति व्याघ्राः वने कालिज तिष्ठन्ति तिष्ठन्ति वने स्येनः तिष्ठति कालिजलाई स्येनः भनौँ है। त्यहाँ पक्षिणां नामानि अपि सन्ति चित्रपदकोशे पश्यन्तु तत्र। वने गजः विहरन्ति हरिण अस्ति वने गजाः विहरन्ति वने हरिणः मृगः मृगः क्रीडति क्रीडति अस्तु तिष्ठति वसति क्रीडति किमपि प्रयोक्तुं शक्यते। वने हंसाः क्रीडन्ति वने हंसाः क्रीडन्ति उत्तमम्। अन्यत् वदामः। वने मर्कटः तिष्ठन्ति वने मर्कटाः तिष्ठन्ति उत्तमम् नागाः सन्ति समीचीनम्। अग्रे नयामि अहम् अग्रे गच्छामः किञ्चित्। अत्र एकवचने वने एवं राजधान्यां कृतवन्तः समीचीनं। द्विवचने किं भवति इति अत्र रूपाणि दीयते। कण्डूलः इति डालो इति अर्थः तत्र चित्रपदकोशे पठितवन्तः। फलानि कण्डूलयोः सन्ति। वेदना कर्णयोः अस्ति वेदना कर्णः कर्णयोः कण्डूलः कण्डूलयोः हस्तः हस्तयोः दुवै हातमा हो स्तम्भः स्तम्भयोः योः आएपछि चाहिँ दुईटामा भन्ने हुँदो रहेछ हो। वेदना कर्णयोः अस्ति दुवै कानमा पीडा छ हो। नेत्रयोः दोषः अस्ति दुवै आँखामा अलिक के दोष छ। पुष्पाणि हस्तयोः सन्ति दुवै हातमा पुष्प छन्। दण्डः स्तम्भयोः अस्ति न वा। मित्रयोः मेलनम् अस्ति हो। एवं प्रकारेण गुरु वेदना भनेको के हो? वेदना पीडा वेदना पीडा हो। वेदना कुत्र अस्ति पीडा कर्णयोः अस्ति। कण्डलयो भनेको ढकिया कि डालो छ गुरु? डालो डालो डालोमा हो। कण्डोलः भनेको डालो हो। कण्डोले डालोमा कण्डोलयोः दुई डालोमा अत्र चित्रम् अस्ति न वा। डालो अवगच्छन्ति डालो इति एवं ग्रामे भवति। तथैव आकारान्त शब्दानामपि आकारान्त शब्दहरूको पनि तथैव रूपाणि भवन्ति सप्तम्यां। पुस्तकानि निधानिकयोः निधानिका निधानिकयोः निधानिका भनेको यस्तो दराज आलमारी के भन्नुहुन्छ यसलाई हजुरहरू किं वदन्ति। पुस्तकानि स्थापयन्ति पुस्तक राख्ने र्याक भन्ने कि र्याक भन्न पर्ला गुरु? र्याक भनौँ आलमारी भनौँ दराज भनौँ होइन। निधिका निधानिका फाइलहरू राख्ने हुन्छ नि अफिसमा। आलमारी नै भनिन्छ यो खालकोलाई। आलमारी नै भनौँ है आलमारी नै नेपालीमा फारसीबाट लिएको शब्द हो यो आलमारी नै। निधानिका इति शब्द संस्कृतेन समीचीनं। निधानिका पुस्तकानि निधानिकायाम् अस्ति निधानिकयोः सन्ति। पुस्तकानि निधानिकयोः सन्ति दुईटा निधानिकामा पुस्तक छन्। आभूषणानि पेटिका पेटिकयोः पेटिका पेटिकयोः। लता पेटिका भनेको बक्सा बक्स बाक्सा सन्दुक है। पेटिका भनेको के रहेछ बाक्सा। उहिले काठको बाक्सा हुन्थ्यो नि। लता लता लहरा हो। लता लतयोः ध्वनि मुद्रिका ध्वनि मुद्रिकयोः। ध्वनि मुद्रिका भनेको सिडी हो। क्यासेट हुन्छ नि ध्वनि मुद्रिका क्यासेट ध्वनि मुद्रिका जानीमः। अस्तु गौशाला गौशालयोः हो। पाठशाला पाठशालयोः। एवं प्रकारेण आभूषणानि पेटिकयोः सन्ति। आभूषणानि कुत्र सन्ति?
आभूषणानि पेटिकयोः तयोः सन्ति पुस्तकानि निधानिकयोः सन्ति पुष्पाणि लतयोः सन्ति लतामा गीतानि ध्वनिमुद्रिकयोः सन्ति ध्वनिमुद्रिकयोः गीतानि ध्वनिमुद्रिकयोः सन्ति वाक्यानि वदन्ति वा द्विवचनप्रयोगं कृत्वा प्रयत्नं कुर्वन्ति वा निधानिकयोः पुस्तकानि सन्ति निधानिकयोः वस्त्राणि सन्ति निधानिकयोः पात्राणि सन्ति निधानिकयोः पादरक्षाः सन्ति निधानिकयोः पादरक्षाः सन्ति पेटिकयोः कानि कानि सन्ति वदन्ति वा पेटिकयोः बहूनि वस्तूनि भवन्ति तत्र पेटिकयोः पुस्तकानि सन्ति पेटिकयोः पुस्तकानि सन्ति वस्त्राणि अपि स्युः पेटिकयोः के भन्छ अर्को दाललाई मसलालाई के भन्छ गुरु मसलालाई सन्धितं भन्छ सन्धितानि सन्ति हेरे थिएँ शब्दकोश बिर्सेछु सम्झिन शब्दकोशं पश्यन्तु है वारम्वारं पेटिकामा त पैसो पनि हुन्छ नि पेटिकयोः धनानि द्रव्याणि सन्ति तत्र आभूषणानि अपि स्थापयन्ति भगिन्यः देव्यः पेटिकयोः आभूषणानि द्रव्यमा सिक्का र नोट दुईटैलाई द्रव्य नै भनेर सम्बोधन गर्नु पर्यो नि त तत् बुध्यते सिक्का नोट भन्ने द्रव्य भनेको दुईटै आयो अर्थम च भवति धनम भन्दा पनि सिक्का नोट भन्ने भेद हुँदैन धनम भनेको धनै हो हैन अर्थमपि वक्तुं शक्नुमः अस्तु लतयोः पुष्पाणि लतयोः विकसन्ति लहरामा ध्वनिमुद्रिकयोः गीतानि सन्ति अग्रे गच्छामः इकारान्त द्रोणी शब्द द्रोणी द्रोणी बाल्टी भन्ने अर्थमा द्रोणी द्रोण्योः अंगुली अंगुल्योः दर्वी दर्व्योः पुनः पूरणी पुनः पूरण्योः नदी नद्योः द्रोणी द्रोण्योः द्रोणी भनेको बाल्टी पूर्वमपि अहम् उक्तवान् अस्मि अंगुली जानन्ति अंगुली अंगुल्योः दर्वी क जानाति दर्वी वदन्ति वा चित्रपदकोशं पठितवन्तः दर्वी का अर्थः का वदति दर्व्यो रसादि वस्तु हजुर दर्वी पाकरसं यथा ब्रह्म तत्त्वं न जानाति दर्वी पाकरसं यथा तत्र दर्वी शब्दस्य प्रयोगः दर्वी भनेको डाडु दर्वी भनेको चित्रपदकोशं पश्यन्तु भवन्तः आलस्यं कुर्वन्ति प्रेषितवान् अस्मि प्रिंट आउट कुर्वन्तु तत्र प्रिंट कृत्वा तत्र पुस्तकानि रूपेण स्थापयन्ति चेत् दैनन्दिन व्यवहारे पठितुं शक्यते जङ्गमवाण्यं भवति चेत् पुनः कुत्र गच्छति भवन्तः मुखपुस्तकं चालयन्ति अधिकतया न वा दर्वी दर्व्योः दर्वी भनेको डाडु त्यहाँ चित्रपदकोशमा हेर्नु त दर्वी डाडु रन्ध्र दर्वी अर्को दुलाई दुला परेका डाडु हुन्छ नि अर्को छान्ने रन्ध्र दर्वी समदर्वी पन्यु समदर्वी तत् सर्वं तत्र शब्दाः तत्र सर्वे शब्दाः सन्ति तत्र अस्तु पुनः पूरणी भनेको रिफिल हुन्छ नि डटपेनमा तत्र लेखन्या पुनः पूरणी रिफिल त्यस्तो अपि वदन्ति नदी नद्योः अस्तु वाक्यं पश्यामः जलं द्रोण्योः पूरयति द्रोण्योः पूरयति अंगुलीयके अंगुल्योः स्तः अंगुलीयकं भनेको के हो वदन्ति वा अंगुलीयकं भवन्तः न पठन्ति औठी अंगुलीयके
अङ्गुलीयकं शब्दं तत्र द्विवचने अङ्गुलीयकम् अङ्गुलीयके अङ्गुलीयकानि अङ्गुलीयके अङ्गुल्योः स्तः तैलं दर्व्योः अस्ति तैलं कुत्र अस्ति दर्व्योः तैलं दर्व्योः अस्ति मषि मषि पुनः पूरण्योः अस्ति मषि कुत्र अस्ति पुनः पुरण्योः पुनः पूरण्योः अस्ति मीनाः नद्योः सन्ति मीनाः कुत्र सन्ति मीनाः नद्योः सन्ति एवं वा चक्राणि यानयोः सन्ति चक्राणि यानयोः सन्ति अश्रूणि नेत्रयोः सन्ति दुवै आँखामा नेत्रयोः अलङ्कारः द्वारयोः अस्ति दुवै द्वारमा अलङ्कार छ के झालरहरू सिङ्गारिएको सङ्ग्रहः सङ्गणकयोः अस्ति कुत्र सङ्ग्रहः अस्ति सङ्गणकं भनेको कम्प्युटर हो सङ्गणकयोः दुवै कम्प्युटरमा कुत्र अस्ति सङ्ग्रहः सङ्गणकयोः नेता निर्वाचनयोः जयति नेता कुत्र जयति नेता निर्वाचनयोः जयति एवमस्ति वा अस्तु इदानीं बहुवचनप्रयोगः इदानीं किं बहुवचनप्रयोगः जनाः मार्गेषु गच्छन्ति जनाः कुत्र गच्छन्ति मार्गेषु बाटाहरूमा मार्गे मार्गयोः मार्गेषु मार्गे बाटामा मार्गयोः दुईटा बाटामा मार्गेषु बाटाहरूमा बहुवचनमा सु भवति बहुवचनमा सु आउँछ नि श्लोकमा दो पनि फलानि वृक्षेषु सन्ति फलानि कुत्र सन्ति फलानि वृक्षेषु पायसं चषकेषु अस्ति पायसं कुत्र अस्ति चषकेषु अस्ति आपणिकाः आपणेषु विक्रयणं कुर्वन्ति आपणिकाः आपणेषु विक्रयणं कुर्वन्ति कुत्र विक्रयणं कुर्वन्ति आपणेषु समीचीनं श्लोकाः ग्रन्थेषु सन्ति श्लोकाः कुत्र सन्ति ग्रन्थेषु ग्रन्थेषु श्लोकाः सन्ति ग्रन्थहरूमा पुस्तकेषु च या विद्या परहस्ते गतं धनं अस्ति न वा कार्यकाले सा विद्या न तद्धनं पुस्तकेषु श्लोकाः ग्रन्थेषु सन्ति तत्र बहुवचनेषु हजुर आपणिका भन्नुको के अरे आपणिका भनेको व्यापारीहरू रोशनी साकेजीको बन्द गर्नु न रोशनी साकेजीको नानीले कोलाहलम करोति अस्तु आपणिकः भनेको व्यापारी ल व्यवसायं यः करोति वणिक् भवति सः वार्ताः पत्रिकासु सन्ति पत्रिकायां पत्रिकयोः पत्रिकासु कागदानि सञ्चिकासु सन्ति कागदहरू सञ्चिकाहरूमा छन् पक्षिणः शाखासु उपविशन्ति कुत्र उपविशन्ति पक्षिणः पक्षिणः शाखासु हाँगाहरूमा उपविशन्ति सिंहाः गुहासु वसन्ति सिंहः गुहासु वसन्ति वसन्ति चित्राणि कुत्र सन्ति पुस्तकेषु सन्ति कर्मकरा कुत्र कार्यं कुर्वन्ति कर्मकरा यन्त्रगारेषु कार्यं कुर्वन्ति कर्मकराः यन्त्रगारेषु कार्यं कुर्वन्ति माधुर्यं
यन्त्रागार इति ग्यारेज ग्यारेज् इति यन्त्रागारः फैक्ट्री इति उच्यमानम् बालः सोपानेषु गच्छति बालः कुत्र गच्छति सोपानेषु बालः विद्यालयं गच्छति वा सोपानेषु गच्छति जलं कूपीषु अस्ति जलं कुत्र अस्ति कूपीषु अस्ति जलं कूपीषु अस्ति जनाः कुत्र सञ्चरन्ति जनाः वीथिषु सञ्चरन्ति वीथि भनेको गल्ली वीथि भनेको वीथि शब्दस्य गल्ली इति अर्थः लघु मार्गः भवति खलु बजार हुँदो हुन्छ मसिनो बाटो गल्ली जनाः वीथिषु सञ्चरन्ति तत्र ठमेल क्षेत्रे तत्र वीथि अस्ति न वा वीथ्यः भवन्ति तत्र वीथि वीथ्यः चर्चा गोष्ठीषु प्रचलति चर्चा कुत्र प्रचलति गोष्ठीषु प्रचलति चर्चा गोष्ठीषु प्रचलति अस्तु कमलानि वापीषु विकसन्ति कमलानि कुत्र विकसन्ति वापीषु विकसन्ति वापी भनेको तलाउ वापी कूप तडागादि खन्यते परतुष्टये वापी शब्द वापी भनेको पोखरी लेखन्तु वापी पोखरी वीथि गल्ली नविस्मरन्तु दुईटै दीर्घ इकारान्त शब्द नदी जस्तो रूप है नदी शब्दैव रूपाणि भवन्ति अस्तु जनाः वीथिषु सञ्चरन्ति कमलानि वापीषु विकसन्ति तलाउहरूमा कमल फुल्दछन् इति तत्र अर्थः अस्तु अत्र सप्तमीविभक्ति शब्दानाम् अध्ययनं वयं कृतवन्तः अथ च एतेषां रूपाणि कथं भवति इति विषये वयम् अत्र पश्यामः सर्वे जानन्ति एव हस्तः हस्ते अकारान्त पुल्लिङ्ग एकवचन रूपाणि समीचीनम् हस्तः हस्ते स्यूतः स्यूते का अर्थः स्यूतः अवसि स्यूते स्यूते स्यूतः भनेको के हो स्यूतः इति का स्यूते कि झोला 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 अस्तु उत्तमं स्यूते पुस्तकानि सन्ति स्यूते पुस्तकानि सन्ति आपणः आपणे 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 प्रकोष्ठे आपणे प्रकोष्ठः प्रकोष्ठे मुखं मुखे उद्याने नगरं नगरे अस्तु आकारान्त शब्दानां पेटिका पेटिकायां पत्रिका पत्रिकायां संचिका संचिकायां संचिकायां पाकशाला पाकशालायां घटी घट्यां घट्यां लेखनी लेखन्यां द्रोणी द्रोण्यां द्रोण्यां वीथि विथ्यां और म वाला हस्तः गृहं को हस्ते गृहे उस्तै नै छ समानं रूपं दृश्यते न वा तत्र आकारान्त स्त्रीलिङ्ग शब्दानां तथा च ईकारान्त स्त्रीलिङ्ग शब्दानाम् आम् अथवा यां यां भवति पश्यन्तु पेटिका पेटिकायां घटी घट्यां पत्रिका पत्रिकायां लेखनी लेखन्यां द्रोणी द्रोण्यां वीथि वीथ्यां कूपी कूप्यां वापी वाप्यां पाकशाला पाकशालायां एवं वाक्य प्रयोगं यन्त्रशालायां यन्त्रशाला यन्त्रशालायां गौशाला गौशालायां गौशालायां गावः सन्ति प्रकोष्ठ भनेको के हो प्रकोष्ठ भनेको कोठा प्रकोष्ठः कोठा मम प्रकोष्ठे मेरो कोठामा प्रकोष्ठ भनेको आफ्नो रुम कोठा कोठो हो
अस्तु कक्षा प्रकोष्ठः कक्षा कोठा कार्यालय प्रकोष्ठः कार्यालयकोठा कार्यालय प्रकोष्ठः संगणक प्रकोष्ठः एवं तत्र कोष्ठ इति अपि वक्तुं शक्यते वा? कोष्ठः कोष्ठः आम् कोष्ठः इति वदामश्चेत् तत्र वाक्ये कोष्ठः भवति किल वाक्यमा कोठा हुन्छ नि आम् तत्र ब्राकेट इति उच्यन्ते ब्राकेट आङ्ग्लभाषायां ब्राकेट न गोष्ठ आमाम् कोष्ठ इति कथनेन वाक्ये यत् आगच्छति तद् वयं जानीमः प्रकोष्ठः इति कथनेन गृहे गृहस्य अस्माकं प्रकोष्ठः भवति तत् अवगम्यते समीचीनं तर्हि गृहे कार्यालये भवने प्रकोष्ठः शब्दस्य प्रयोगः कर्तव्यः वाक्यलेखने कोष्ठः इति कथनेन तत्र ब्राकेट् इति अवगम्यते स्पष्टं तत्र केवलं प्र इति उपसर्गः अस्ति तस्मात् पुल्लिङ्गी शब्दः उपसर्गेण धातु अर्थविस्तारः भवति करान्त उकारान्त पुल्लिङ्गशब्दानां रूपाणि पश्यामः गुरुः गुरौ हरिः हरिः हरौ अग्निः अग्नौ हरिः हरौ गुरुः गुरौ अग्निः अग्नौ वटुः वटुः बालक वटुः वेदं पठति वटुः मन्त्रं पठति वटुः खलु लघुबालकः यः गुरुकुलं गच्छति इदानीमेव सः वटुः भनेको वटु साना बालकलाई वटु भनिन्छ वटु 8 वर्षका बालक वटुकाः वटवः वटु भनेको सानो बालक है वटु वटौ निधिः निधौ तरु निधौ निधौ निध्यौ न निधौ तरु तरु तरौ समीचीनं राशि राशौ राशि राशौ राशि राशौ तरु तरौ एवं रीत्या अग्रे वाक्याभ्यासं कुर्मः इदानीं ऋकारान्तशब्दानाम् अभ्यासं कुर्मः समीचीनं भ्राता भ्रातृ शब्द ऋकारान्त पुल्लिङ्ग भ्रातृ शब्द भ्राता भ्रातरौ भ्रातरः इति वयं पठितवन्तः पूर्वमेव न वा तत्र भ्राता भ्रातृ भ्रातरि कर्ता कर्तरि कर्तरि नेता नेतरि नेतरि नेता नेतरि वस्तु उकारान्त नपुंसकलिङ्ग शब्द अश्रु वस्तु वस्तुनि वस्तुनि अश्रु अश्रूणि श्मश्रु श्मश्रुणि मधु मधुनि एवं प्रकारेण ऋकारान्त स्त्रीलिङ्ग शब्द समानं रूपं भवति समीचीनं मातृ माता सप्तम्य मातरि आमा मा भन्नु पर्यो भने मातरि न मातरि न दारेषु न सौदर्ये न चात्मजे न मातरि न दारेषु भवति न वा मातरि न आमामा न पत्नीमा हो व्यक्ति व्यक्त्यां इकारान्त स्त्रीलिङ्ग शब्द व्यक्ति व्यक्त्यां सृष्टिः सृष्ट्यां बुद्धिः बुद्ध्यां मतिः तत्र विकल्पेन मतौ अपि भवति व्यक्तौ अपि सृष्टौ अपि भवति ल व्याकरणमा केही सूत्रहरू लाग्छन् र विकल्पले पनि रूपद्वयं तत्र भवति इकारान्त स्त्रीलिङ्ग शब्दाः गुरु एउटा कुरा सोधौँ कि गुरु यो अग्निलाई पुल्लिङ्गी शब्द मानियो व्यक्तिलाई स्त्रीलिङ्ग शब्द मानियो यो कसरी किन भयो होला यो चाहिँ तपाईको लिङ्गानुशासनमा उपदेश गरिएको हुनाले है त्यो लिङ्गानुशासनमा त्यसरी नै उपदेश गरिएका शब्दहरू हुने भएकाले
एउटा र अर्को 3 प्रत्यय भएका शब्दहरू प्राय स्त्रीलिङ्गी हुन्छन् हो। त व्यक्तिमा अग्निमा चाहिँ इकारान्त त्यो प्रातिपदिकै हो भने व्यक्तिहरूमा चाहिँ 3 प्रत्यय भएर धातुमा 3 प्रत्यय भएर बनिएका शब्दहरू स्त्रीलिङ्गमा हुन्छन् ल। यसको लागि हामीले कोशहरूमा पनि ध्यान दिनुपर्छ है। शब्दकोश हुँदो लिङ्गानुशासनम व्याकरण शास्त्रमा हामीले ध्यान दिनुपर्छ है। अग्निलाई पूजा गर्दा त पुरुषको रूप हेरेर पूजा गरिन्छ होइन गुरु? यहाँ फेरि स्त्रीलिङ्गमा राखियो भन्ने कुरो गर्नु होला न। पुत्र ल धेनु शब्द उकारान्त स्त्रीलिङ्ग शब्द संस्कृतमा नि शब्दको लिङ्ग हुन्छ, व्यक्तिसँग त्यसलाई शब्दलाई मतलब हुँदैन, कहिलेकाहीँ मिल्छ पनि। मूल कुरो चाहिँ शब्दको लिङ्ग हुन्छ। शब्दको प्रकृति अनुसार लिङ्ग विधान गरेका छन् आचार्यहरूले ल। शब्दानां लिङ्गानि भवन्ति। धेनुः शब्द पश्यन्तु, धेनुः चन्चु चन्च्वा चुच्चो पक्षिणां चन्चु भवति किल, चराहरूको चुच्चो चन्च्वा। रज्जुः डोरी रज्ज्वां वधूः दीर्घ उकारान्त शब्द वध्वां शब्द रूपाणि भवन्तः ध्यानेन। विकारान्त शब्द दुईटा हुन्छन्, यसको भिन्नता यहाँ आएन नि, एउटै मात्र आयो है। पुत्र ऋकारान्त शब्द हजुर, रिकारको रि रि दुईटा लघु र दीर्घ हुन्छ नि त। दीर्घ ऋकारान्त शब्दको प्रयोगमा यहाँ अहिलेको छैन, ल्याइएन है। त्यो अप्रचलित छ, अप्रसिद्ध शब्दहरू हामीले यहाँ अत्र आवश्यकता नास्ति। समीचीनं। दीर्घ ऋकारान्त धातुहरू छन्, प्रातिपदिकहरू छैनन् ल। शब्द नास्ति वा? शब्दा न सन्ति अत्र, प्रातिपदिकानि न भवन्ति, धातवः भवन्ति। समीचीनम्। अस्तु, एतेषां शब्दानां प्रयोगं कृत्वा इदानीं वयं वाक्यानि वदामः वा? अत्र एकवचने द्विवचने बहुवचने कुत्रापि प्रयोक्तुं शक्यते। वदन्ति वाक्यानि वदन्ति भवन्तः? यथा स्यूते हस्ते स्यूते वस्त्राणि सन्ति, प्रकोष्ठे बालकाः क्रीडन्ति। तत्र द्विवचनं बहुवचनमपि प्रयोगं कुर्वन्तु। हस्तः हस्तयोः हस्तेषु एवं कर्तुं शक्यते। उद्यानेषु पुष्पाणि सन्ति, उद्याने पुष्पाणि सन्ति, उद्यानयोः पुष्पाणि सन्ति, उद्यानेषु पुष्पाणि सन्ति। एवं नगरे नगरयोः नगरेषु। वाक्यानि वदन्ति वा? अत्र शब्दाः सन्ति, एतेषां वाक्यप्रयोगं कृत्वा वदन्तु भवन्तः। गुरु त्यसले हातले दिन्छ भन्दाखेरि सह हस्तेन ददाति हुन्छ र गुरु? हुन्छ नि, हस्तेन पनि हुन्छ, हस्तेन पनि हुन्छ। तृतीया विभक्ति हो त्यो। अहिले हामी सप्तमी पढ्दैछौँ। आगच्छति तस्य। होइन गुरु, एकचोटि यो सह हस्ताभ्याम ददाति हुन्छ कि सह हस्तेन ददाति हुन्छ? हस्तेन ददाति पनि हुन्छ, हस्ताभ्याम ददाति पनि हुन्छ। एक हातले दियो भने हस्तेन ददाति, दुवै हातले दियो भने हस्ताभ्याम ददाति। दुई वचन। अनि त्वम अस्त्रण प्रहरसि भन्दा तिमीले हतियारले प्रहार गर्छौ हुन्छ गुरु? त्वम अस्त्रेण प्रहरसि? हजुर, भवति भवति। तिमीले हतियारले प्रहार गर्छौ। तत्र कारण अर्थमा तृतीया, साधनार्थे तृतीया भइरहेछ त्यहाँ हो। अनि फुलहरू फुल्छन् भन्दा पुष्पे विकसतः भनेर मिल्छ र गुरु? पुष्पे विकसतः द्विवचन, पुष्पम विकसति, पुष्पे विकसतः पुष्पाणि विकसन्ति। प्रथमा विभक्ति द्विवचन। फुलहरू फुल्छन् भन्दा संस्कृतमा के भन्ने त गुरु? दुईटा फुल भनेन त्यहाँ? फुलहरू भन्दा पुष्पाणि विकसन्ति भन्ने बहुवचन भयो पुष्पाणि। पुष्पे भन्दा बिग्रन्छ गुरु, पुष्पे विकसतः भन्दा बिग्रन्छ। पुष्पे भन्दा दुईटा फुल फुल्छन् भन्ने भयो, हरू भएन।
हजुर हजुर नेपालीमा त दुईटालाई पनि हरू भन्ने भएकोले त्यो मान्दा हुन्छ, तर पुष्पाणी विकसन्ति भन्नु चाहिँ दिव्य हो। हजुर हजुर हस् भाषामा अलिक अलिअलि स्वतन्त्रता पनि हुन्छ, कहाँ कति वचन प्रयोग गर्ने, किनभने नेपाली आङ्ग्लादेशी भाषायां तत्र द्विवचनं न भवति, तत्र बहुवचन स्थाने अपि संस्कृतेन द्विवचनमपि प्रयोक्तुं शक्यते, द्विवचनस्य स्थाने बहुवचन प्रयोगमपि कर्तुं शक्यते व्यवहारे। हो, हामी दुईजना जान्छौँ भने पनि वयं गच्छामः इति वक्तुं शक्यते, हामी जान्छौँ इति वक्तुं वयं पठामः, वयं लिखामः, वयं भ्रमामः इति व्यवहारे अस्ति। समीचीनम्। इदानीं समय जातः। लेख्दाखेरि नववादने पर्यन्तम्। अस्तु, तर्हि पठित्वा विश्रामं कुर्मः। अत्र सप्तमी विभक्ति प्रसङ्गः अस्ति, एकम् अहं लिखामि। पुस्तके विद्या परहस्ते धनं कार्यकाले समुत्पन्ने दशा विद्या न तद्धनं धनं प्रयोगः कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु बहुवचनं, पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। वदतु, पुस्तकेषु च या विद्या, वदतु, परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। कार्यकाले समुत्पन्ने पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु या विद्या परहस्ते कर्ताको आत्मा गतं गएको धन र पुस्तकेषु किताबमा भएको पुस्तकहरूमा भएको स या विद्या भएको विद्या पनि अर्काका हातमा भएको पैसो र पुस्तकमा भएको धन मेरो त मेरै हो, तर अर्काका हातमा छ, मैले उसलाई दिएको छु हो भने कार्यकाले समुत्पन्ने
आवश्यकता काम भएको परेका बेलामा लेखौँ न सजिलोमा होइन। कार्यकाले समुत्पन्ने काम परेका बेलामा नशा विद्या नपर्दैन विद्या न न त विद्या हुन्छ काम काम दिन्छ हो न त धनम न धनम न त त्यो धनले नै काम दिन्छ। अस्य कः सारः? अतः विद्या र धन साथमा नै हुनुपर्दछ। स्पष्टम्? पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनम्। अर्काको हातमा परेको पैसो धन तपाईलाई चाहिएको बेला आफ्नै पैसो पनि रुँदै माग्नु परेको छ कि छैन? हजुरहरूले तथा भवति न वा जीवने स्वस्य धनम् अपि बहुवारं वदत् उक्त्वा उक्त्वापि न प्राप्यते हो। भवान् ददाति स पुनः न ददाति तथा भवति न वा जीवने। अनन्तरं पुस्तके विद्या अस्ति पुस्तके अस्ति मम पार्श्वे तत् पुस्तकम् अस्ति इति उक्त्वा भवान् तिष्ठति हो। अनन्तरं यदा वाक्यं वदतु इति अहं वदामि न जानन्ति। चित्रपदकोशे तु अस्ति एव शब्दाः सन्ति एव तत्र परन्तु मस्तिष्के विद्या नास्ति बुद्धौ विद्या नास्ति चेत् कार्यं न भवति। अतः विद्या र धन साथमा उपस्थित हुनुपर्छ है। गोजीमा पैसो हुनु पर्यो हो मस्तिष्कमा आफूसँगै साथमा विद्या हुनु पर्यो नत्र त्यसले दुःख दिन पनि सक्छ। इति श्लोकस्य तात्पर्यम्। श्लोकान् वदन्ति वा? वदन्तु इदानीं। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। समीचीनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। उत्तमम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। विद्या उच्चारण गर्दा ध्या इति नवक्तव्यं ल। ध्या होइन द्या द्या विद्या न तु विद्या
स्पष्टं पुनः वदतु स्पष्टं। विद्या विद्या पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्ये काले समुत्पन्ने न सा विद्या न तद्धनम्। विद्या उत्तमम् एवम् उच्चारणं तत्र दकार यकारयोः संयोगः विद्या द्या विद्यालय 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 एवं विद्यालय न तु विद्यालय इति कतिपय मूर्खाः एवं लिखन्ति मूर्खाः विद्यालय इत्यपि लिखन्ति न वा विद्या न तु ध्या अस्तु उत्तमं विद्यालय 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 पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। सम्यक् अस्ति अस्तु वदन्तु वदन्तु अग्रे वदन्तु अन्ये वदन्तु। अस्तु तर्हि अद्यतनकक्षा एतावत् भवतु। भवन्तः श्लोकान् अपि उक्तवन्तः लिखितवन्तः वा सर्वे लेखनं कृतवन्तः बहवः शीघ्रमेव गच्छन्ति किमर्थं शीघ्रं गच्छन्ति शयनं कुर्वन्ति वा अस्तु किम् आवश्यकं पत्रं नमो नमः गुरु राधे राधे नमो नमः वदतु देवीजी गच्छति वा आं गुरु अस्तु अस्तु शुभरात्रि भवतां सर्वेषां कल्याणं भवतु परमात्मा श्रीकृष्णः शुभं कुर्यात् जयतु संस्कृतं जयतु नेपालदेशः जयतु श्री प्राणनाथः नमो नमः। धैर्यं यस्य पिता क्षमाश्च जननी शान्तिश्चिरम्